नमो नमः। राष्ट्रे जाग्रयामः इति प्रसंगे अहम् किञ्चित् विवक्षुरस्मि। अद्य मम कथनस्य विषयः अयमस्ति यत् राष्ट्रस्य जागरणाय आत्मनः जागरणं सर्वादौ आवश्यकम्। केनापि महात्मना कथितम्, आत्मनः परिवर्तनेन युगस्य परिवर्तनं भवति, समयस्य परिवर्तनं भवति। यदि परिवर्तनशीले जगति वयम् आत्मानं न परिवर्तनं कारयिष्यामः तर्हि शरीररूपपुरुषः कल्याणं न भविष्यति। शरीररूपपुरुषः कल्याणार्थम् आत्मनः परिवर्तनम् आवश्यकम्। आत्मनः परिवर्तनेन परिवारस्य, ग्रामस्य, नगरस्य, समाजस्य, राष्ट्रस्य, विश्वस्य कल्याणं निहितमस्ति। आत्मनः परिवर्तनम् इति जिज्ञासायाम् इति पापृच्छायाम् उत्तरं दातुं शक्यते यत् प्रथमं वयं सर्वे स्वावलम्बिनः स्याम। यदि परावलम्बिनः स्यामः तर्हि आत्मोन्नतिर्भवितुं नार्हति। शरीरं रूपं राष्ट्रं जागरयितुं वयं स्वकीयं कर्म स्वयं कुर्याम। चेतना करिष्यामः तर्हि अस्य देहस्य, अस्य राष्ट्रस्य अवहेलनं भविष्यति इति। एकचषकपरिमितं जलं पातुम् इच्छामः तदर्थं वयं स्वयं गत्वा किं जलम् आनेतुं न शक्ष्यामः? अवश्यं शक्ष्यामः। साधारणजीवने अनेकानि कार्याणि भवन्ति, यानि कार्याणि वयं स्वयं कर्तुं समर्थाः भविष्यामः। अतः अधिकाधिकं कार्यम् अस्माभिः एवं कर्तव्यमिति। अनेन शरीरस्य सञ्चालनं भवति, मूमेण्ट् भवति, एकः व्यायामरूपः इदं कार्यम्। अस्य शरीररूपव्यायामात् न प्रमदितव्यं। यथा योगः क्रियते चित्तवृत्तेः निरोधार्थं, तथैव अन्यानि कार्याणि यानि दिवसे भवन्ति तानि कार्याणि यदि अस्माभिः कृतानि भवन्ति तर्हि शरीरं स्वस्थं भवति, सक्रियं भवति। एतदपि परमावश्यकं भवति। तदनन्तरम् आत्मनः कार्यं सम्यक्तया अनुपालनं, यत् विहितं कार्यम् अस्माकं कृते अस्ति सर्वकारणे
सर्वकारणप्राप्तं भवतु अथवा यत् ये यत् कार्यं सर्वकारस्य अधीनं नास्ति अन्यावृत्ति या भवति प्राइवेट सेक्टर इत्यादिकं तत्रापि यदि वयं कार्यं कुर्मः तत् कार्यमपि निष्ठापूर्वकं करणीयं समयस्य अनुपालनं सर्वादौ समायाति समयस्य अनुपालनं राष्ट्रजागरणाय प्रथमं सोपानम् अत्र न अवहेलनं भवेत् अनेन सम्पूर्णं सङ्घटनं सम्पूर्णं गणः सम्पूर्णा संस्था न तु आदर्शरूपं रूपा वा भवति अत्र सर्वे कर्मकरिणः सर्वे अधिकारिणः सर्वे साधारणकर्मकर्तारः अलस्यम् अनुगमिष्यन्ति यदि समयस्य अनुपालनं सम्यक्तया सर्वैः एव करणीयं स्यात् तर्हि सङ्घटनस्य संस्थायाः समितेः विभागस्य सम्भागस्य संस्थानस्य अवश्यं कल्याणं भवति निष्ठापूर्वकं समयस्य अनुपालनात् अनन्तरं निष्ठापूर्वकं कर्तव्यस्य अनुपालनं भवति यत् यत् कार्यं क्रियते तत् तत् कार्यं निष्ठापूर्वकं करणीयमस्ति पुनश्च वयं सर्वे संसाधनसम्पन्नाः भवेम रिसोर्स् डेवलप्मेण्ट् यदि अस्माभिः तादृशं संसाधनं न भवेत् तर्हि यथा धनाभावात् देशः न चलति तथैव संसाधनस्य अभावात् मानवः दुर्बलः भवति एकः दुर्बलः मानवः संसाधनविरहितः मानवः सम्यक्तया कार्यं कर्तुं नार्हति अतः संसाधनस्य समृद्धिः अस्माभिः करणीयं तदनन्तरं व्यक्तित्वस्य निर्माणम् एतदपि राष्ट्रस्य जागरणाय महत्त्वं यतोहि अस्माकं व्यक्तित्वम् अन्येषाम् उपरि महत्त्वं पातयिष्यति तस्य चिन्तनम् अवश्यं करणीयं सर्वत्र वाग्व्यवहारे व्यवहारे कार्यकरणसमये यथा अस्माभिः पूर्वसुरभिः कथितम् अस्ति मुखम् उत्तमसम्भाषणाय कर्णौ उत्तमश्रवणाय हस्तौ परोपकाराय पादौ परोपकाराय एवमेव अस्माकं प्रत्यङ्गं परोपकाराय प्रेरिताः भवेयुः अनेन सर्वेषां कल्याणं भविष्यति राष्ट्रजागरणात् पूर्वम् आत्मनः जागरणं भवेत् सुनियन्त्रितः भूत्वा जितेन्द्रियः भूत्वा एकस्य साधोः प्राणा इव सुस्थिराः भूत्वा वयं स्वकीयेषु कार्येषु दत्तावधानः सर्वं कार्यं सम्पादनीयं चेत्
तत्र अस्माकं देशस्य कल्याणं राष्ट्रस्य कल्याणं निहितं भवेदिति नमो नमः।